षड्विंशः सर्गः। ताटकावधः। मुनेर्वचनमक्रीबं श्रुत्वा नरवरात्मजः राघवः प्राञ्जलिर्भूत्वा प्रत्युवाच दृढव्रतः। पितुर्वचननिर्देशात् पितुर्वचनगौरवात् वचनं कौशिकस्येति कर्तव्यमविशङ्कया अनुशिष्टोऽस्म्ययोध्यायां गुरुमध्ये महात्मना पित्रा दशरथेनाहं नावज्ञेयं हि तद्वचः सोऽहं पितुर्वचः श्रुत्वा शासनाद् ब्रह्मवादिनः करिष्यामि न सन्देहस्ताटकावधमुत्तमं गोब्राह्मणहितार्थाय देशस्यास्य सुखाय च तव चैवाप्रमेयस्य वचनं कर्तुमुत्थितः एवमुक्त्वा धनुर्मध्ये बद्ध्वा मुष्टिमरिन्दमः ज्याघोषमकरोत्तीव्रं दिशः शब्देन नादयन् तेन शब्देन वित्रस्तास्ताटकावनवासिनः ताटका च सुसंक्रुद्धा तेन शब्देन मोहिता तं शब्दमभिनिध्याय राक्षसी क्रोधमूर्छिता श्रुत्वा चाभ्यद्रवद्वेगाद्यतः शब्दो विनिसृतः तान् दृष्ट्वा राघवः क्रुद्धां विकृतां विकृताननां प्रमाणेनातिवृद्धां च लक्ष्मणं सोऽभ्यभाषत पश्य लक्ष्मणयक्षिण्या भैरवं दारुणं वपुः भिद्येरन् दर्शनादस्य भीरूणां हृदयानि च येनां पश्यदुराधर्षां मायाबलसमन्वितां विनिवृत्तां करोम्यद्य हृतकर्णाग्रनासिकां न ह्येनामुत्सहे हन्तुं स्त्रीस्वभावेन रक्षितां वीर्यञ्चास्य गतिं चापि हनिष्यामीति मे मतिः एवं ब्रुवाणे रामे तु ताटका क्रोधमूर्छिता उद्यम्य बाहू गर्जन्ति राममेवाभ्यधावत विश्वामित्रस्तु ब्रह्मर्षिर्हुङ्कारेणाभिभर्त्स्यतां स्वस्ति राघवयोरस्तु जयं चैवाभ्यभाषत उद्धून्वानारजोघोरं ताटका राघवा बुभौ राजो मोहेन महता मुहूर्तं सा व्यमोहयत् ततो मायां समास्थाय शिलावर्षेण राघवौ अवाकिरत्सु महता ततश्चक्रोध राघवः शिलावर्षं महत्तस्याः शरवर्षेण राघवः प्रतिवार्योपधावन्त्याः करौ चिच्छेदपत्रिभिः ततश्चिन्नभुजां श्रान्तामभ्याशो परिगर्जतीं सौमित्रिरकरोत्क्रोधाद्धृतकर्णाग्रनासिकां कामरूपधरा सद्यः कृत्वा रूपाण्यनेकशः अन्तर्धानं गता यक्षी मोहयन्ती स्वमायया अश्मवर्षं विमुञ्चन्ति भैरवं विचचारः ततस्तावाश्मवर्षेण कीर्यमाणो समन्ततः दृष्ट्वा गाधिसुतश्रीमानिदं वचनमब्रवीत् अलन्ते घृणया रामपापेशा दुष्टचारिणी यज्ञविघ्नकरी यक्षी पुरा वर्धेत मायया वध्यतां तावदेवैषा पुरा सन्ध्या प्रवर्तते रक्षांसि सन्ध्याकालेषु दुर्धर्षाणि भवन्ति हि इत्युक्तस्तु तदा यक्षीमश्मवृष्ट्याभिवर्षतीं दर्शयन् शब्दवेधित्वं तां रुरोधसायकैः सारुद्धा शरजालेन मायाबलसमन्विता अभिदुद्रावकाकुत्स्थं लक्ष्मणं च विनोदुषी तामापतन्तीं वेगेन विक्रान्तामशनीमिव शरेणोरसि विव्याधा सा पपातममार च तां हतां भीमसङ्काशान् दृष्ट्वा सुरपतिस्तदा साधु साध्वतिकाकुत्स्थं सुराश्च समपूजयन्नुवाच परमप्रीतः सहस्राक्षः पुरन्दरः सुराश्च सर्वे संहृष्टा विश्वामित्रमथा ब्रुवन्मुने कौशिकभद्रन्ते सेन्द्राः सर्वे मरुत्कणाः तोषिताः कर्मणानेन स्नेहं दर्शय राघवे प्रजापतेर्भृशाश्वस्य पुत्रान् सत्यपराक्रमं तपोबलभृतो ब्रह्मन् राघवाय निवेदय पात्रभूतश्च ते ब्रह्मं तवानुगमने धृतः कर्तव्यं च महत्कर्म सुराणां राजसूनुना एवमुक्त्वा सुराः सर्वे जग्मुर्हृष्टा यथा गतं विश्वामित्रं पूजयन्तस्ततः सन्ध्या प्रवर्तते ततो मुनिवरः प्रीतस्ताटकावधतोषितः मूर्ध्नि राममुपाघ्राय इदं वचनमब्रवीत् इहाद्य रजनीं रामवसेम शुभदर्शने श्वः प्रभाते गमिष्यामस्तदाश्रमपदं मम विश्वामित्रवचः श्रुत्वा हृष्टो दशरथात्मजः उवास रजनीं तत्र ताटकाय वने सुखं मुक्तशापं वनं तच्छ तस्मिन्नेव तदाहनि रमणीयं विभभ्राज यथा चैत्ररथं वनं निहत्यतां यक्षसुतां स रामः प्रशस्यमानः सुरसिद्धसङ्घैः उवास तस्मिन् मुनिना सहैव प्रभातवेलां प्रतिबोध्यमानः इत्यार्षे श्रीमद्रामायणे वाल्मीकिये बालकाण्डे ताटकवधो नाम षड्विंशः सर्गः।